संस्कृतव्यवहारसाहस्री चलच्चित्रम्। तत् नूतनं चलच्चित्रं दृष्टवती किम्? परह्यः एव वयं दृष्टवन्तः। चित्रगृहं पूर्णम् आसीत्। वयं प्रवेशकानि अपि न प्राप्तवन्तः। छायाचित्रणं बहु सुन्दरम् अस्ति। कथा सामान्या एव। नायकस्य अभिनयः अद्भुतः अस्ति। सङ्गीतं श्रुतिमधुरम् अस्ति। अहम् एतत् चतुर्थवारं पश्यन् अस्मि। सः बहु प्रसिद्धः दिग्दर्शकः। नूतनं किमपि न आसीत्। बहु जामितकारकम् आसीत्। एतस्य चलच्चित्रस्य कृते सा सर्वोत्तम अभिनेत्री इति पुरस्कारं प्राप्तवती। मह्यं विनोदपूर्णम् अथवा रहस्यमयं चलच्चित्रं रोचते। एषः मम प्रियतमः अभिनेता। एतस्याः सर्वाणि चलच्चित्राणि काल्पनिकविज्ञानकथाः भवन्ति। युद्धकलाविषयकं बहु आकर्षकं चलच्चित्रम् अग्रिममासे आगमिष्यति। नमस्ते, संस्कृतव्यवहारसाहस्री। अहम् अवश्यं तद् द्रक्ष्यामि। शिक्षकाः। प्राचार्यः आगतः किम्? अस्मिन् वर्षे परीक्षायाः आरम्भः मार्चमासे भविष्यति। गणितस्य अध्यापकः अस्ति किम् इति पश्यतु। परश्वः विरामः भविष्यति। भवतः विभागे कति छात्राः सन्ति? मम विभागे 30 छात्राः सन्ति। भवतः वेतनश्रेणी का? वार्तापत्रं पठितवान् किम्? सर्वकारेण अस्माकम् अभियाचनाः अङ्गीकृताः। 30% अधिवेतनम् उद्देशितम् अस्ति। एतस्य नियमस्य अन्वयः अग्रिमवर्षतः भविष्यति। परीक्षाविभागस्य उत्तरदायित्वं मम अस्ति। क्रीडाविभागस्य प्रमुखः कः अस्ति? विज्ञानकार्यशाला आयोजनीया अस्ति। नमस्ते, संस्कृतव्यवहारसाहस्री। आन्तर्शालेयन नृत्यस्पर्धायाम् अस्माकं छात्राः प्रथमपुरस्कारं प्राप्तवन्तः। अग्रिमे रविवासरे पालकशिक्षकमेलनं भविष्यति। एतस्य मातरम् आह्वयिष्यामि। अहं विरामस्य निवेदनपत्रं दत्तवान् अस्मि। सः अद्य अर्धदिनस्य विरामं स्वीकृतवान्। लिपिकारः अद्य न आगतवान् एव। इदानीं भवतः कालांशः अस्ति किम्? न, इदानीम् अहं कार्यरहितः अस्मि। संशयः अस्ति चेत् पृच्छतु। ज्ञातं किम्? टिप्पणीं लेखितवन्तः किम्? अद्य एतावदेव पर्याप्तम्। एतस्य अनुच्छेदस्य अन्ते समापयामः। कृपया पुनः एकवारं वदतु। श्वः कक्ष्या आगमनतः पूर्वम् एतत् पठित्वा आगच्छतु। एतत् अहं न ज्ञातवान्। किं भोः, सम्यक् पठति खलु? नमस्ते, संस्कृतव्यवहारसाहस्री। भवान् भवतः विशेषकार्यम् इतोपि न दत्तवान्। प्रश्नपत्रिका सज्जीकृता किम्? आम्, आरम्भं कृतवान् अस्मि। एषः एकम् अपि प्रश्नं सम्यक् न उत्तीर्णवान्। कोऽपि उत्तरं जानाति किम्? किं भोः कोलाहलः? इदानीन्तनछात्रास्तु
एतस्य वर्षस्य फलितांशः कथम् अस्ति? गतवर्षस्य अपेक्षया उत्तमम्। सः कथम् एतावतः अङ्कान् प्राप्तवान्? परीक्षकाणाम् औदार्यम्। ग्रीष्मविरामस्य आरम्भः कदा? साक्षात्कारार्थं 35 जनाः आगतवन्तः। स्त्रियः। गृहकार्यं समाप्तं किम्? आम्, समाप्तप्रायम्। गतानि 2-3 दिनानि कुत्र आसीत् भवती? नमस्ते, संस्कृतव्यवहारसाहस्री। अहं मातृगृहं गतवती। एषु दिनेषु श्यामलयां मिलितवती किम्? मम प्रातः आरभ्य बहुकार्याणि। कर्मकरी अद्य पुनः न आगतवती। अतिथयः श्वः आगमिष्यन्ति। अद्य शाकविपणिं गच्छामः किम्? अद्य समयः नास्ति भोः, श्वः गमिष्यामः। अग्रिममासे वयं वस्त्रप्रक्षालनयन्त्रं क्रेषयामः। समीपे एकः नूतनः सर्ववस्तु आपणः उद्घाटितः अस्ति। रमायाः पुत्र्याः विवाहः निश्चितः इति श्रुतवती। अद्य आरभ्य तस्मिन् आपणे काचपात्राणां न्यूनमूल्येन विक्रयणम् अस्ति। किञ्चित् शर्करां ददाति किम्? एतस्य पाककृतिं मां वदति किम्? आगच्छतु, देवालयं गच्छामः। नमस्ते, संस्कृतव्यवहारसाहस्री। वेशभूषणानि। एतत् युतकं सुन्दरम् अस्ति। एतत् पादत्राणं नूतनं किं मित्र? एतां शाटिकां कुत्र क्रीतवती? अञ्चलः कथम् अस्ति? एतस्याः शाटिकायाः अनुरूपः चोलः एव न लब्धः। भवतः ऊरुकस्य विन्यासः विशिष्टः एव भोः। अत्याधुनिकः विन्यासः मित्र। मम समीपे अपि एतादृशं कर्णाभरणम् अस्ति। शाटिकायाः परिणामः बहु न्यूनः। एषः वर्णः भवत्याः युज्यते। एतस्य स्वेदकस्य कृते कियत् दत्तवान्? अहं नूतनम् ऊरुकं क्रेतुम् इच्छामि। तस्य केशविन्यासं पश्यतु। बहु सुन्दरमस्ति खलु एतत्? शाटिकया सा प्रौढा इव दृश्यते। कङ्कणस्य विन्यासः आकर्षकः अस्ति। तादृशी शाटिका आवश्यकी। नमस्ते, संस्कृतव्यवहारसाहस्री। कार्यालयः। अत्र हस्ताङ्कनं करोतु। आगामिसप्ताहे मां पश्यतु। कार्यालये भवान् कस्मिन् स्थाने नियुक्तः? अहं विक्रयणविभागस्य व्यवस्थापकः अस्मि। भवान् कति दिनानां विरामं स्वीकरोति? प्रतिदिनं भवान् विलम्बेन आगच्छति। कार्यालयस्य समयः समाप्तः, श्वः आगच्छतु। आयकरविभागतः पत्रम् आनीतं किम्? एतस्य प्रतिलिपिं सर्वेभ्यः प्रेषयतु। तत् पत्रं कदा ददाति? 5 निमेषेषु कृत्वा ददामि। सः विरामं स्वीकृतवान् अस्ति। तं देयादेशं वित्तकोषे निवेशितवान् किम्?
एतद्विषये श्वः मां पुनरपि स्मारयतु। एतेन आवेदनपत्रेण सह छायाचित्रमपि आवश्यकम्। नमस्ते, संस्कृतव्यवहारसाहस्री। भवतः कृते सन्देशद्वयम् अस्ति। कृपया उपविशतु। तस्य स्थानपरिवर्तनम् अभवत्। तस्याः पदोन्नतिः अभवत्। मन्त्रिणा सह मेलनसमयः निश्चितः अभवत् किम्? श्वः सर्वेषां कार्यालयसदस्यानाम् एकं मेलनं भविष्यति। मेलनस्य समयः कः? सिन्हामहोदयः भवन्तम् आहूतवान्। सः कदा आगमिष्यति? अस्तु, परिशीलयामः। सा सञ्चिका कस्य समीपे अस्ति? आगच्छतु, चायं पिबामः। भोजनविरामः कदा? अस्माकम् अधिकारी शीघ्रकोपी अस्ति। सः बहु समयपालकः। लेखापरीक्षणं कदा अस्ति? श्वः सर्वेषां कर्मचारिणां कार्यावरोधः भविष्यति। तद्विषये अहं विस्मृतवान् एव। एतत् कस्य उत्तरदायित्वम्? भवतः कार्येन अहं सन्तुष्टः अस्मि। नमस्ते, संस्कृतव्यवहारसाहस्री। आरोग्यम्। कथम् अस्ति भवतः स्वास्थ्यम्? कथम् अस्ति भवत्याः स्वास्थ्यम्? इदानीं सम्यक् अस्ति। मम महती पादवेदना अस्ति। वैद्यः रक्तपरीक्षां कारयितुम् उक्तवान्। श्वः उदरस्य क्षकिरणपरीक्षा करणीया भविष्यति। रक्तपरीक्षायाः परिणामपत्रं कदा प्राप्यते? अस्थिभङ्गः कथम् अभवत्? सोपानतः पादः स्खलितः, अतः पतितवान्। औषधबन्धं कदा निष्कासयन्ति? ह्यः बहुवारं वमनम् अभवत्। मम वमनशङ्का अस्ति। वैद्यं दृष्टवान् किम्? किमर्थं तावत् क्षुवति? मम धूली प्रत्युर्जता अस्ति। अहम् अतीव श्रान्तिम् अनुभवामि। मुखस्य किम् अभवत्? नमस्ते, संस्कृतव्यवहारसाहस्री। पलाण्डुप्रत्युर्जता कारणतः विस्फोटम् अभवत्। मम शिरः भ्रमति। ज्वरः अस्ति किम्? बहु कृशा अभवत् भवती। मम स्वास्थ्यं सम्यक् न आसीत्। प्रतिदिनं सूच्यौषधद्वयं स्वीकरणीयम् अस्ति। लवणं न्यूनं खादितुम् उक्तवती वैद्या। सः चिकित्सालयं प्रवेशितः। तस्याः कृते कूपीत्रयं रक्तम् आवश्यकम्। समये रोगस्य निदानम् अभवत्, अतः सा रक्षिता। मम मधुमेहः अस्ति इति वैद्यः उक्तवान्। अहं होमियोपथी औषधानि एव स्वीकरोमि। एकसप्ताहस्य औषधं दत्तवान् वैद्यः। मम यकृते कोऽपि समस्या अस्ति। तस्याः हृदयाघातः अभवत्। मम प्रातः आरभ्य स्वल्पा शिरोवेदना। नमस्ते।